अनन्याधीन कल्याणम अन्यमंगल कारणम जगन्निदानं मद्वंदं द्वंद्वं वंदामहे वयम्। सर्वेभ्यः स्वागतं सुप्रभातं च। अत्र कार्यशाला यद्यपि समाप्ता भवति ह्यः सायङ्काले एव, तथापि अद्य अन्तिमा कक्ष्या प्रातः भवति। कक्ष्या अन्तिमा, परन्तु उत्कृष्टतमाः आचार्याः पाठयन्ति। अतः अस्माकं विशेषः अधुना ह्यः आचार्यैः उक्तरीत्या यदि भवतां सन्देहाः अवश्यं सन्देहाः भवन्त्येव, भवन्तः एव पृच्छन्तु, अथवा आचार्यैः पृच्छ्यते चेत् कृपया समाधानं वदन्तु। आचार्याः स्फटीकरिष्यन्ति सर्वम्। अन्यच्च सङ्कलय्य सर्वं सङ्गृह्य वदेयुः आचार्याः। अतः तेभ्यः स्वागतं समर्प्य प्रणामं समर्प्य च प्रार्थये। कृपया प्रारभ्य। श्री गुरुभ्यो नमः। आचार्यैः उक्तरीत्या यदि छात्राणां मनसि पाठविषये सन्देहः यदि अस्ति तर्हि ते स्वकीयं सन्देहम् अत्र उपस्थापयितुं शक्नुवन्ति। अथ च न्यायप्रकाशपाठनस्थले केषु स्थलेषु कुत्रचित् केषुचित् स्थलेषु काठिन्यं तु अनुभूतमेव स्यात्। यदि कस्मिन् स्थले काठिन्यम् अनुभूतम् इति प्रदर्शयन्ति तर्हि तत् काठिन्यं निराकर्तुं शक्यते। कोऽपि आगच्छति? मत्वर्थलक्षणः अस्तु, मत्वर्थलक्षणविचारः वक्तव्यः अस्ति। मत्वर्थलक्षणविचारः बहु दीर्घः वर्तते। तत्र किम् अपेक्षते, प्रारम्भतः वा मध्ये वा, संग्रहेण तत्स्वरूपं वक्तव्यम्। अन्यत् किमपि वक्तव्यं वा, केषाञ्चित् अपेक्षा अस्ति वा? भेदः मास्तु। सत्यं, तादृशस्थले तादृशे कर्मणि उभयोरपि सहाधिकारः यत्र वर्तते तत्र एवमेव अस्ति इति मीमांसानुसारेण। नास्ति, स्वतन्त्र नाम एकाकी सः न कर्तुं प्रभवति इति नास्ति। अन्यत् किमपि वर्तते वा कस्यापि? अस्तु, आक्षेपलभ्यः कर्ता व्याकरणविचारः तावदेव वा अन्यदपि अस्ति वा किमपि? वदतु। ऋषयाज्येनानुयाजान् यजति इति विषयः। तत्र मतत्रयं किम् अस्ति इति स्पष्टीकर्तव्यम्। तर्हि त्रयः विषयाः, तदपेक्षा अधिकं न वक्तुं शक्यते। अस्तु, इदं त्रयं भवत् पर्याप्तम्। तर्हि मत्वर्थलक्षणविषये प्रथमः प्रश्नः वर्तते।
तत्र किञ्चित् अहं निरूपयामि। पुस्तकपङ्क्तिवाचनपुरस्सरं न निरूपयामि, यतः तथा सति अधिकः कालः भवेत्। सारं निरूपयामि, यथा अवबुद्धो भवति विषयः तथा करोमि। अत्र मीमांसकमते शाब्दबोधविषये एकः विलक्षणः प्रकारः वर्तते। वाक्यं सर्वेषां समानं भवति, परन्तु अर्थवर्णनवेलायां काचन रीतिः पृथक् एभिः अङ्गीक्रियते मीमांसकैः। तत्र विवक्षितांशः कः? बहवः विषयाः भवन्ति, तथापि भावप्रधानमाख्यातम् इति स्मृतिम् अनुसृत्य आख्यातार्थभावनामुख्यविशेषकं बोधं स्वीकुर्वन्ति मीमांसकाः। आख्यातार्थभावना मुख्यविशेषकबोधम्। अनेनैव तत्र भावनायाः आख्यातार्थत्वं, भावनया आक्षेपलभ्यः कर्ता इति विषयस्यापि उपक्षेपः जातः। तादृशभावनायां विधिवाक्ये विधेयत्वमस्ति। विधिर्नाम शाब्दी भावना, आख्यातार्थभावना तु न विधिः, सा विधेया भावना भवति। अस्तु, आख्यातार्थभावना या विधेया तस्याः अपि अंशत्रयं भवति। तदस्माभिः कथम् अवगन्तव्यम् इत्युक्ते, अहं एवं वदामि, कश्चन प्रयत्नः क्रियताम् इति। कश्चन प्रयत्नः कर्तव्यः इति मया यदा उच्यते, सः पृच्छति कस्मिन् विषये प्रयत्नः कर्तव्यः इति पृच्छति वा न? तर्हि कुत्र प्रयत्नः कर्तव्यः इति तस्य अपेक्षा वर्तते। तत् नोच्यते चेत् सः न प्रयतते, न जानाति किमनेन उक्तम् इति। यदा मया विषयः निर्दिश्यते अस्मिन् कर्मणि प्रयत्यताम् इति, तदा सः पृच्छति किमर्थं प्रयत्नः कर्तव्यः, तेन कः लाभः इति पृच्छति वा न वा? अत्र तर्हि किञ्चित् साध्यं फलं निर्देष्टव्यं भवति। अनेन इदं भावयेत्, अनेन इदं भावयेत् इति कथनानन्तरमपि कथम् इति तस्य आकाङ्क्षा भवति। यदा न कर्तुं जानाति, तस्यां दशायाम् अनेन साधनेन कथं तत् फलं सम्पादनीयम् इति आकाङ्क्षा तिष्ठति। तदा तस्य प्रकारो वर्णनीयः भवति। अनेन इत्थं प्रकारेण इदं फलं साधयेत् इति। तर्हि एतत् अंशत्रयम् अवगतं चेत् इदानीं सः प्रवर्तितुं शक्नोति। त्रयः ये अंशाः उक्ताः, तेषु एकः अपि अंशः अज्ञातः भवति चेत् तदा प्रवृत्तिर्न भवति। इदं निश्चितमस्ति। अत एव अंशत्रयम् इति उच्यते भावनायाः। यतः विधिना प्रवृत्तिर्जननीया पुरुषस्य, अतः पुरुषस्य यावदपेक्षितं तत्सर्वमपि तत्र आवश्यकम्। अतः साध्यांशः, साधनांशः इति कर्तव्यतांशः इति अंशत्रयम् अवश्यं निर्देष्टव्यं प्रमाणवाक्येन। ततः परमेव सः प्रवर्तितुं शक्नोति। इदमेव अंशत्रयम् इति अस्ति। इदम् अत्रैव तिष्ठति। पुनः विधिवाक्यम् आलोचयामः। अत्र भावनायां भाव्यत्वेन विधिवाक्ये अहं कथयामि, भाव्यत्वेन यदन्वेति, साध्यत्वेन यदन्वेति तत् एकमेव भवेत् इति नियमः। एकमेव साध्यं भवति, साध्यद्वयं न भवति। तत् कुतः इत्युक्ते, अत्र भावना कृत्यपरपर्याय, यत्तनापरपर्याय वर्तते। कृतिः करोति इति यदा उच्यते,
सः करोति कृञ् धातुः एककर्मकः वर्तते, द्विकर्मकः न भवति। केचन धातवः द्विकर्मकाः भवन्ति, परन्तु कृञ् धातुः तत्र नास्ति। एकमेव कर्म वक्तव्यमस्ति। भावना अपि कृतिः एव भवति, कृतिरूपा भवति इति कृत्वा तत्रापि एकमेव साध्यं भवेत् इति अयं नियमः। यदि कुत्रचित् साध्यद्वयम् एकस्मिन् वाक्ये निर्दिष्टं भवति चेत् तत्र वाक्यं भित्त्वा वाक्यद्वयं करणीयं भवति। अतः वाक्यभेदः न अनुमन्यते इति कृत्वा एकमेव साध्यं भावनायां वक्तव्यमस्ति। एवं विधेयं यदस्ति तत् कथं भवेत्, एकमेव भवेत् इति नियमः अस्ति वा न वा इति चिन्तनीयमस्ति। विधेयं एकमेव भवेत् इति अस्ति नियमः, परन्तु कुत्रचित् अनेकमपि विधेयम् एकीकृत्य विधातुं शक्यते। अनेकं विधेयं भवति चेदपि तत् एकीकृत्य विधातुं शक्यते। अस्य कोऽर्थः, एकीकृत्य विधातुं शक्यते इत्यस्य कोऽर्थः, कथम् एकीकरणं भवति तत् किञ्चित् पश्यामः किं भवति। वाक्ये बहूनि पदानि भवितुम् अर्हन्ति। सर्वेषाम् अपि पदानां भावनावाचकं यत् पदमस्ति तेन पदेन सह सम्बन्धो भवति। इदमपि स्पष्टं वर्तते। एकम् उदाहरणं वदामि। रामः गच्छति, रामः ग्रामं गच्छति, रामः यानेन ग्रामं गच्छति, रामः नगरात् यानेन ग्रामं गच्छति। इतोपि दीर्घं कर्तुं शक्यते खलु, एकैकं किमपि विशेषणं योजयित्वा। अत्र गच्छति इति यत् क्रियापदं वर्तते तत्रैव सर्वस्यापि अन्वयः अस्ति। रामः गच्छति, ग्रामं गच्छति, यानेन गच्छति, नगरात् गच्छति, एवं रीत्या तत्र सर्वे ययोः द्वयोः पदयोः सह उच्चारणे सति अस्माकं बोधो जायते। तत्र अन्वयः अस्ति इति अस्माभिः ज्ञातव्यं, परस्परान्वयः अस्ति। रामः ग्रामम् इति द्वयोः पदयोः उच्चारणे सति किम् अवगम्यते? किमपि न अवगम्यते। रामः गच्छति इति पदयोः उच्चारणे अवगमः अस्ति, ग्रामं गच्छति इत्युक्तेपि अवगम्यते, परन्तु रामो ग्रामम् इति केवलम् उच्यते चेत् अस्माकं बोधो न जायते। किं पदं, किमपि क्रियापदम् उच्यताम् इति वयं पृच्छामः। अनेन इदम् एकं स्पष्टीभवितुम् अर्हति यत् क्रियापदेन सहैव कारकपदानां सर्वेषां सम्बन्धः अस्ति। क्रियापदेपि धात्वर्थेन सह, धात्वर्थः क्रिया, धात्वर्थेन सह कारकाणां सम्बन्धः इति वैयाकरणाः। मीमांसकास्तु धात्वर्थम् अपि कारककोटौ निक्षिपन्ति, आख्यातार्थः क्रिया तेन सह सम्बन्धः इति वदन्ति। मीमांसकानाम् अयमेव विशेषः वर्तते। तर्हि इदानीं सर्वेषाम् अपि कारकाणां आख्यातार्थेन अन्वयः वक्तव्यः अस्ति। तत्र कोऽपि क्लेशः नास्ति, अन्वयः भवितुम् अर्हति। एकं साध्यम् अन्वेति, साध्यत्वेन अन्वेति, अन्यानि कारकाणि तत्र अन्वयं प्राप्नुवन्ति। कारकाणि कदाचित् करणम् एवं बहुविधान्यपि भवितुमर्हति, अनेकानि करणान्यपि भवितुमर्हन्ति। परन्तु एतेषु सर्वेषु सत्सु कर्मत्वेन यद् अन्वितमस्ति तद्भवति उद्देश्यं। भावनायां तद् उद्देश्यं विधिस्थले तद् उद्देश्यत्वेन भवति। इतराणि कारकाणि यानि अन्वयं प्राप्तानि सन्ति भावनायां
तेषां विधेयता वाच्या। तत्र विधेयता स्थलेपि कानिचित् कारकाणि प्रागेव ज्ञातानि भवेयुः तदा तेषु विधेयता नास्ति, तदंशे अनुवादः इति उच्यते। परन्तु अज्ञातः यः अंशः वर्तते कारकेषु तस्य अंशस्य विधेयता अवश्यं स्वीकार्या भवति। तादृशो अंशः कदाचित् एकः कदाचित् अनेकः अनेकविधोऽपि भवितुम् अर्हति। परन्तु तत्र किं क्रियते अस्माभिः तेषां कारकाणां पार्ष्ठिकं सम्बन्धम् आदाय उपकार्योपकारकभावादि सम्बन्धम् आदाय तत्र एकं विशिष्टं कल्पयित्वा विशिष्टं विधीयते इति उच्यते। यदि तद्वाक्यम् उत्पत्तिवाक्यं भवति, उत्पत्तिविधिः विनियोगविधिः प्रयोगविधिः अधिकारविधिः इति अस्ति खलु, यदि उत्पत्तिविधिर्भवति तदानीं विशिष्टविधिः सम्भवति। अस्माभिः एकम् इदं ज्ञातव्यम्, उत्पत्तिविधौ विशिष्टविधिः सम्भवति। उत्पत्तिः जाता चेत् ततः परं विनियोगः कश्चन विनियोगविधिः आगच्छति चेत् तत्र विशिष्टविधिः नास्ति। एवञ्च विशिष्टविधिः उत्पत्तिविधौ भवति। इदमेव उच्यते प्राप्ते कर्मणि नानेको विधातुं शक्यते गुणः अप्राप्ते तु विधीयन्ते बहवोऽपि एकयत्नतः। एवञ्च उत्पत्तिविधौ विशिष्टविधिः सम्भवति। यत्र अनेकं विधेयं आयाति तत्र सर्वस्यापि एकं विशिष्टं रूपं सम्पाद्य विधेयता भवति। उदाहरणं सोमेन यजेत। सोमेन यजेत इति वाक्यं कीदृशस्य विधेः उदाहरणं? यत्र उभयमप्राप्तं तत्र विशिष्टं विधत्ते इति तत्र पङ्क्तिः अस्ति। एवञ्च कर्मापि अप्राप्तं तस्य अङ्गं गुणः अपि अप्राप्तः वर्तते, द्वयमपि अत्र विधेयं, तर्हि किं करणीयं? विशिष्टं विधीयते। सोमेन यजेत इति वाक्यं कीदृशं वर्तते? अत्र यजेत इति यजधात्वर्थः यागः, सः अपि अन्यतः अप्राप्तः वर्तते, अतः विधेयः। एवं सोमेन इति सोमपदं सोमद्रव्यपरं तद्द्रव्यमपि अत्र विधेयमस्ति। अनयोः द्वयोर्विधेयता उद्देश्यता कस्य इत्युक्ते अध्याहृतस्य यत्किञ्चिदिष्टस्य अत्र उद्देश्यता। तथा च किञ्चिदिष्टम् उद्दिश्य सोमः यागः इति द्वयं यदा विधेयं तदा वाक्यभेदपरिहाराय अस्माभिः सोमयागयोः वैशिष्ट्यं सम्पाद्यते। कथं वैशिष्ट्यम् इति आलोचनीयम्। अग्रे यदि पृथग् वाक्यम् एवं चिन्त्यतां, केवलं कल्पनामात्रम्, एकं वाक्यं यागमात्रस्य विधानं करोति, अपरं वाक्यं सोमेन यजेत इति सोमद्रव्यमात्रस्य विधानं करोति यागोद्देशेन, तदानीं कः सम्बन्धः अवगम्यते? यागस्य द्रव्यस्य च अस्ति। द्रव्येण यागः कर्तव्यः, यागस्य तु द्रव्याकाङ्क्षा वर्तते, देवतोद्देशेन द्रव्यत्यागः भवति यागः। अतः यागे द्रव्यसम्बन्धः वर्तते। स एव सम्बन्धः इदानीं स्वीकर्तव्यः। अस्मिन् वाक्ये सम्बन्धो वर्तते द्रव्यस्य यागस्य च इति कृत्वा सोमविशिष्टयागः सम्बन्धो वर्तते चेत् वैशिष्ट्यं भवति खलु। एवञ्च सोमविशिष्टयागः अत्र विधीयते इति वक्तव्यम्। सोमविशिष्टः इति यदा उच्यते विशिष्टस्य एकत्वात् विशिष्टं विधेयम् एकं जातं। विशिष्टस्य अन्तः परिशीलने क्रियमाणे अंशद्वयं वर्तते, विशेषणं विशेष्यम् इति द्वयमस्ति। परन्तु इदानीं श्रूयमाणवाक्ये विधेयस्य एकत्वम् आगतं, विशिष्टं विधेयम् इति। तथा च सोमविशिष्टयागः विधेयः। परन्तु अत्र एकः क्लेशः। सोमेन इति तृतीयान्तस्य कारकतृतीया खलु, तस्य कुत्र अन्वयः इत्युक्ते आख्यातार्थे अन्वयः। यागस्यापि करणत्वेन आख्यातार्थभावनायाम् अन्वयः वर्तते। तर्हि अनयोः कथम् अन्वयः भवति? सोमस्य आगे अन्वयः एव नास्ति, किं करणीयं, कथं भविष्यति इत्युक्ते तदर्थमेव लक्षणा स्वीक्रियते। अस्मिन् वाक्ये लक्षणं
सोम शब्दस्य कुत्र लक्षणः इत्युक्ते सोम सम्बन्धिनी मत्वर्थलक्षणा इति उच्यते खलु। मत्वर्थः कः? सम्बन्धी। एवञ्च सोमसम्बन्धी यागः, सोमसम्बद्धः यागः विधीयते। एवञ्च तस्य अभिलापकशब्दः सोमवता यागेन। इदानीं किं जातं? मत्वर्थलक्षणायां सर्यां सोमवान् यागः एव। सोमवान् कः इत्युक्ते यागः, स एकः विशिष्टः, सोमविशिष्टो यागः, सः अत्र विधीयते इति मत्वर्थलक्षणा अस्ति। एतादृशमत्वर्थलक्षणा स्वीकारं परिहर्तुं लक्षणा इत्युक्ते सा जघन्यवृत्तिर्भवति। मुख्यवृत्त्या शक्तिवृत्त्या एव वाक्यघटकपदानाम् अर्थान् स्वीकृत्य वाक्यार्थबोधः वर्ण्यते चेत् तद्वरं मुख्यः कल्पः भवति। परन्तु यत्र शक्यार्थमादाय एव वाक्यार्थवर्णने किञ्चित् बाधकम् उपस्थितं भवति तत्र लक्ष्यार्थः स्वीकर्तव्यो भवति। तर्हि प्रकृते तद्विचारेव निर्धारणीयं किं शक्यार्थमादाय एतस्य वाक्यस्य अर्थवर्णनं कर्तुं शक्यते न वा। यदि न शक्यते इति स्थास्यति तदा एव लक्ष्यार्थः स्वीकर्तव्यः, अन्यथा तु लक्ष्यार्थस्वीकारः अन्याय्यः भवति। एतदर्थं तत्र विचारः प्रवर्त्यते किं सोमशब्दस्य शक्यार्थं द्रव्यमेव आदाय अस्मिन् वाक्ये अर्थवर्णनं कर्तुं शक्यं न वा। तदा तत्र प्रकारद्वयम् आयाति। सोमस्य यागस्य तु विधेयत्वं वर्तते एव, तदा सोमस्य कथम् अन्वयः करणीयः? कारणत्वेन अन्वयो भवतु वा साध्यत्वेन अन्वयो भवतु वा। यागस्य करणत्वेन अन्वयः, सोमस्य साध्यत्वेन अन्वयः, अथवा यागस्य साध्यत्वेन अन्वयः, सोमस्य करणत्वेन अन्वयः। भावनायां स्थानं वर्तते, रिक्तं स्थानं वर्तते। साध्याकाङ्क्षा साध्यस्य अन्वयार्थम् एकं स्थानमस्ति, करणस्य अन्वयार्थम् अपरं स्थानमस्ति। पदद्वयम् अत्र अस्ति। यागः सोमः उभयोर्मध्ये एकस्य साध्यत्वेन अन्वयः, अपरस्य साधनत्वेन करणत्वेन अन्वयः भवतु। अन्वयः कर्तुं शक्यते खलु, तत्र कः क्लेशः अस्ति? इदं वैयधिकरण्येन अन्वयः इति उच्यते। वैयधिकरण्येन सोमयागयोर्वैयधिकरण्येन अन्वयः इत्यस्य कोऽर्थः? विभिन्नरूपेण अन्वयः। एकस्य साध्यत्वेन अन्वयः, अपरस्य साधनत्वेन अन्वयः। एवम् अन्वयः यः अस्ति सः वैयधिकरण्येन इति अत्र निर्दिष्टः अस्ति, विभिन्नरूपेण अन्वयः। इदानीं यदा यागस्य साध्यत्वेन अन्वयः क्रियते तदा सोमस्य करणत्वेन अन्वयः क्रियते चेत् सम्यक् वाक्यार्थः भवति। सोमेन यागं भावयेत्, सोमद्रव्येण अयं यागः कर्तव्यः। इदं तु सम्यक् अस्ति। सोमयागः सोमद्रव्येणैव कर्तव्यः अस्ति, सम्यक् अस्ति। इदं वाक्यार्थस्तु समीचीनः। परन्तु कः क्लेशः? अत्र यागस्य उद्देश्यत्वेन अन्वयः कृतः अस्ति खलु। उद्देश्यविधेययोः किं स्वरूपम् इत्युक्ते यत् ज्ञातं तद् उद्देश्यं भवति वाक्ये, यद् अज्ञातं तद् विधेयं भवति वाक्ये। एवञ्च वाक्ये उद्देश्यांशः विधेयांशः इति विभागः क्रियते चेत् ज्ञातः अंशः यः अस्ति सः भवति उद्देश्यः, अज्ञातः अंशः विधेयः। वाक्यम् अज्ञातमंशं बोधयितुमेव आगतं भवति। एवञ्च तद् विशिष्टविधिवाक्यम् अप्राप्ते शास्त्रम् अर्थवत् इति न्यायेन विधेयांशे प्रवर्तते। तर्हि यागांशः इदानीम् उद्देश्यांशे वर्तते चेत् तर्हि तस्य ज्ञातत्वं वक्तव्यं। यागः इति यागपदार्थः ज्ञायते, परन्तु यागसामान्यं प्रति तु अनेन वाक्येन द्रव्यं न विधीयते। विशिष्य एकं यागं, विहितं यागं प्रत्येव विधीयते। तर्हि यागस्य विधिः कुत्र अस्ति? इतः प्राक् यागस्य विधायकं वाक्यं किमस्ति? किमपि नास्ति। तर्हि अनेनैव वाक्येन यागः विधेयः इति कृत्वा यागस्य उद्देश्यत्वम् अस्मिन् वाक्ये न सम्भवति।
अनेन वाक्येन यागो विहितश्चेत् इतः परं यागोद्देशेन किञ्चित् अन्यत् विधातुं शक्यते, परन्तु प्रप्रथमवाक्ये एव यागस्य उद्देश्यत्वेन अन्वयः कर्तुं न शक्यते अप्राप्तत्वात्। तर्हि तस्य विधानं कर्तव्यं, तर्हि साध्यत्वेन अन्वयः यागस्य न सम्भवति। अस्तु, सोमस्य साध्यत्वेन अन्वयः भवतु, यागस्य करणत्वेन अन्वयः भवतु, इदानीं क्लेशो नास्ति। सोमः यः अस्ति सः लोकप्रसिद्धं द्रव्यं, तस्य विधानेनैव ज्ञानम् आवश्यकम् इति नास्ति। लोकप्रसिद्धाः अपि पदार्थाः वाक्ये उद्देश्यत्वेन स्वीक्रियन्ते, तत्कृते साधनं विधीयते विधिवाक्येन। यथा पशुकामः इति अस्ति, पशुरूपफलोद्देशेन यागः विधीयते। तर्हि पशुः कुत्र विहितः इति अस्माभिर्न पृच्छ्यते। पशुविधानं कुत्र अस्ति इति प्रश्नः उदेति किं? नोदेति। कुतः? लोकप्रसिद्धम् अर्थम् उद्दिश्य साधनं विधीयते। तद्वत् यागविशेषः लोकप्रसिद्धः भवितुमर्हति वा? न भवितुमर्हति। केवलं विधिनैव प्रमेयः वर्तते इति कृत्वा अस्य कृते अस्माकं विशिष्य विधायकं वाक्यम् अपेक्ष्यते यागस्य विधानार्थम्। अतः सः क्लेशः आसीत्। परन्तु सोमः यदि साध्यत्वेन भावनायां क्रियते तदा सोमः लोकप्रसिद्धः भवति, लोकप्रसिद्धं द्रव्यम्, अतः तदुद्दिश्य यागो विधीयते इति वक्तुं शक्यते, क्लेशो नास्ति। समीचीनम्, एवमपि सम्भवति। परन्तु एकः दोषः, वाक्ये सोमेन इति तृतीयान्तं पदं वर्तते, परन्तु अर्थानुसारेण तु सोमम् इति भवद्भिः अन्वयः क्रियते। अयमेकः दोषः वर्तते। यागेन सोमं भावये इति। एवञ्च वाक्ये श्रूयमाणा या तृतीया, तस्याः तृतीयायाः करणत्वम् अर्थः भवति, तस्य अर्थस्य परित्यागः कृतः, अन्यः अर्थः स्वीकृतः इति अयं दोषस्तु वर्तते। अस्तु, अन्योपि दोषः वर्तते, अदृष्टद्वयकल्पनापत्तिः। यागेन सोमस्य साधनं नाम किं स्यात्? सोमद्रव्यं तु प्रागेव सिद्धमस्ति, तस्य यागे क्रियमाणे किं भवति इत्युक्ते कश्चन संस्कारः इति वक्तव्यम्। प्राक् सिद्धस्य द्रव्यस्य पश्चात् काचन क्रिया विधीयते चेत् सा क्रिया तस्य द्रव्यस्य उत्पादिका न भवति, किन्तु संस्कारिका भवति। व्रीहीन् प्रोक्षति इति अस्ति। व्रीहयः प्रागेव लब्धाः सन्ति, तेषां व्रीहीणां प्रोक्षणं विधीयते चेत् इदं प्रोक्षणं व्रीहीणां संस्कारो भवति। अनेन संस्कृताः व्रीहयः अग्रे व्रीहिभिर्यजेत इति यागसाधनत्वेन विनियुक्ताः भवन्ति। तैरेव प्रोक्षितैः व्रीहिभिः पुरोडाशं निर्माय यागः कर्तव्यः इति अस्ति अन्यत्र। एवम् अत्रापि प्राक् सिद्धस्य सोमद्रव्यस्य यागेन संस्कारो वाच्यः। तर्हि एवं संस्कृतः भवति सोमः। संस्कृतस्य सोमस्य कुत्र उपयोगः? संस्कारमे मात्रं फलम् इति कुत्रापि नास्ति। संस्कारे कृते कस्यचित् द्रव्यस्य तस्य अग्रे विनियोगः वक्तव्यः। प्रकृते सोमद्रव्यस्य पुनः विनियोगः वक्तव्यः। पुनर्विनियोगः इत्युक्ते यागेन यदि अस्ति चेदपि अस्ति इति स्वीकृत्य गच्छामः। यागः देवतोद्देशेन द्रव्यत्यागमात्रं, प्रक्षेपः न कृतः, त्यागमात्रं कृतं, तर्हि अनेन सोमस्य संस्कारो जातः। अस्य संस्कृतस्य सोमस्य पुनः एकत्र विनियोगः वक्तव्यः। तस्य पुनः यागः भवतु, तेन यागो भवतु। इदानीं पश्यतु, मम कुत्र विवक्षा अदृष्टद्वयकल्पनापत्तिर्वक्तव्या। यागेन सोमद्रव्यस्य यः संस्कारः जातः, किं तत्र संस्कारः किं जातं, कः विशेषः उत्पन्नः इति अस्माभिः प्रत्यक्षं दृश्यते किं? न दृश्यते। तर्हि तत्र यागेन यः संस्कारो जातः सः अदृष्टः इति वक्तव्यम्। यागे कृते सति सोमद्रव्ये तेन किञ्चित् अदृष्टमुत्पन्नम्, अदृष्टसंस्कारः जातः इति वक्तव्यम्। एकम् अदृष्टं जातम्, इदमेकं कल्पनीयम्।
पुनश्च तेन सोमेन स्वर्गार्थम् अन्यत् किञ्चित् कृतं चेत् तत्रापि दृष्टं नास्ति इति कृत्वा पुनः अदृष्टं कल्पनीयम्। अदृष्टद्वयकल्पनापत्तिः। अदृष्टद्वयकल्पनं दोषः कदा भवति यदि एकेनैव अदृष्टेन कल्पितेन कार्यं चलति तदा अदृष्टद्वयकल्पनं गौरवादेव अन्यायः इति कृत्वा अयं दोषः। किञ्च अत्र यागे देवतोद्देशेन द्रव्यत्यागं कृत्वा त्यक्तस्य द्रव्यस्य अग्नौ प्रक्षेपः विहितः अस्ति। जुहोति ग्रहैर्जुहोति। तर्हि सोमस्य देवतोद्देशेन त्यागं कृत्वा अग्नौ प्रक्षेपः क्रियते चेत् इतः परं तस्य कोऽपि अवशेषः नास्ति। तेन किं कर्तुं शक्यते अग्रे? कर्तुमपि अवकाशः नास्ति। अतः यागेन सोमं भावयेत् इति पक्षः न समीचीनः अस्ति। उभयोरपि सामानाधिकरण्येन अन्वयः इति एकः कल्पः आगतः अस्ति। यागोऽपि भवति, प्रक्षेपोऽपि भवति वा? आं भवति। यागः कृतः खलु, अवशिष्टो भागः अस्ति। अत्र त्यक्तस्य प्रक्षेपः तर्हि त्यक्तस्य प्रक्षेपे सति यः अंशः प्रक्षिप्तः सोमस्य ततु तस्य भक्तिभाव एव, तेन अग्रे उपयोगः नास्ति। अन्यदपि अस्ति एवम्। अत्र वार्तिककार भाष्यकारयोः मतभेदो वर्तते। यागार्थं यत् द्रव्यं सम्पादितमस्ति तत् समग्रमपि देवतायै सम्पादितमस्ति। सर्वत्र देवता सम्बन्धो वर्तते। परन्तु अग्नौ प्रक्षेपः, अग्नये इदं न मम इति यदा त्यागः क्रियते समग्र द्रव्यस्य त्यागः भवति। ततः कञ्चित् भागं स्वीकृत्य तस्यैव त्यागः इति नास्ति। परन्तु प्रक्षेपस्तु कस्यचिदेव अंशस्य, प्रक्षेपः कश्चन संस्कारः, प्रक्षेपस्तु अवदानेन पृथक्कृत्य स्वीकृतस्यैव भवति अग्नौ प्रक्षेपः। परन्तु अवशिष्टं यद्द्रव्यमस्ति तदपि देवतायै त्यक्तमेव इति भाष्यकाराणाम् आशयः। पुरोडाशोऽपि समग्रः पुरोडाशः देवतायै त्यक्तः, प्रक्षेपस्तु व्यवधानसंस्कृतभागस्य इति एकस्य भागस्य प्रतिपत्त्यन्तरं प्रक्षेपोऽपि प्रतिपत्तिः। प्रतिपत्तिः अवशिष्टस्य तु भक्षणादिकं प्रतिपत्तिः वर्तते। तदेव विधानात् विधिबलात् प्रतिपत्तिकर्म देवतायै त्यक्तम्। इदानीं यद् अवशिष्टमस्ति तत् किं करणीयं? यत्र कुत्रचित् अवकरेण प्रक्षेप्तुं शक्यते, अतः तत्र प्रतिपत्तिकर्म विधीयते इति भाष्यकाराणाम् आशयः। तस्मिन् पक्षे कः क्लेशः इत्युक्ते शेषात् स्पृष्टकृते समवद्यते इति अस्ति। अवशिष्टभागः यः अस्ति तस्मादेव भागं स्वीकृत्य स्पृष्टकृद्यागः सम्पादनीयः अस्ति। स्पृष्टकृद्देवता अन्या भवति। अन्यदेवता द्रव्य सम्बन्धी द्रव्यस्य अन्यस्यै देवतायै पुनः दानं न शक्यते, यतः यजमानस्य स्वत्वं नास्ति। इदानीं यजमानः स्वीकर्तुं न शक्नोति। तदा किं कर्तव्यं भवति? विधिबलादेव पुनः स्वीकारः कल्पनीयः। स्पृष्टकृद्देवतायै तत्रैव शेषांशस्य दानार्थम् इति एकः दोषः वर्तते। तत्परिहारार्थं वार्तिककारैः किं क्रियते? समग्रपुरोडाशः देवतायै न त्यज्यते। यावत् द्रव्यं सम्पादितमस्ति तत् सम्पूर्णं देवतायै न त्यज्यते, न त्यक्तव्यमस्ति। अवदानेन पृथक् कृतः यः भागः, यस्य प्रक्षेपः क्रियते, स एव भागः इदानीं देवतायै दीयते। तत्रैव स्वत्वम् अपगच्छति यजमानस्य। पुनश्च तस्यैव अंशस्य समग्रतया अग्नौ प्रक्षेपः। एवं इदानीम् अवशिष्टभागात् शेषात् स्पृष्टकृते समवद्यति कर्तुं शक्यते। पुनः संस्कारः क्रियते खलु तस्य।
नाम अवदानसंस्कारस्तु अस्ति पुनः न अवशिष्यते एव इति। अवशिष्यते तस्य पुनः प्रतिपत्तिकर्मणा सः शेषः भवति खलु अपादानरूपेण सृष्टिकृत्यागे उपयुक्तः भवति तस्य शेषः तत्सम्बन्धी देवतायै त्यक्तस्यैव प्रतिपत्तिः। देवतायै त्यक्तस्य देवतायै त्यक्तस्य प्रतिपत्तिस्तु प्रक्षेपमात्रम् यथा देवतायै अवत्तः यः अंशः भागः स एव त्यक्तः तस्यै देवतायै तस्य तु प्रतिपत्तिः अग्नौ प्रक्षेपमात्रम् अवशिष्टः यः अंशः अस्ति अयमपि उपयुक्तः भवति यागे अस्मादेव खलु उपयोगः जातः अस्मादेव अवदानं कृत्वा यागः निर्वर्तितः वर्तते अतः अस्य उपयोगः वर्तते तर्हि तस्मात् इतोपि अग्रे ये उपयोगाः विधिना कर्तव्यतया विहिताः ते सर्वे कर्तुं शक्यन्ते पुनः स्वीकारस्य अपेक्षा नास्ति अस्य यजमानस्य स्वत्वम् अवशिष्टांशे वर्तते एव इति। अस्तु एतत् मया अत्र किमर्थम् उक्तम् यः आर्थिककारपक्षः स्वीक्रियते चेत् यः सोमभागः देवतोद्देशेन त्यक्तः पुनश्च होमेन भस्मीकृतश्च तस्यैव अंशस्य यागेन संस्कारः भवेत् अवशिष्टः यः अंशः अस्ति तस्य तु न संस्कारः जातः एवञ्च संस्कृतः यः सोमांशः तस्य तु सर्वांशेन नष्टत्वात् इतः परं तेन किमपि कर्तुं न शक्यते अतः नष्टः सः सोमः साक्षात् स्वर्गं जनयति इत्युक्तेपि अदृष्टमेव एकं किञ्चित् कल्पनीयं स्यात् अतः अदृष्टद्वयकल्पनापत्तिः इति दोषः अत्र आगच्छति। भाष्यकारपक्षः एवं वार्तिककारपक्षः यदेव अत्र श्रौतप्रक्रियायां श्रौतप्रक्रियायाम् एवमस्ति ग्रहनामकपात्रं भवति प्रथमतः सोमद्रव्यं यदस्ति तत् आनीयते तत् एकीकृत्यैव आनीयते ततः गृहीतस्य द्रव्यस्य कुट्टनं कृत्वा ततः रसनिष्पादनं क्रियते एकं पाषाणमयं पात्रं भवति तत्रैव कुट्टनं क्रियते ततः परं तस्य रसनिष्पीडनेन रसं निष्कासयन्ति एतावत्पर्यन्तं तत्र विभागः कोऽपि नास्ति परन्तु यदा रसः निष्पन्नो भवति तदा ग्रहनामकपात्रैः तस्य रसस्य ग्रहणं कृत्वा स्थापयन्ति तत्र ग्रहणे मन्त्राः सन्ति उपयां गृहीतोऽसि इत्यादि मन्त्राः सन्ति एवञ्च तत्र मन्त्रपुरस्सरं ग्रहनामकपात्रे गृहीतः रसः यः अस्ति स एव रसः तत्तद्देवतायै यागकाले उपयुज्यते इदानीं किमस्ति ग्रहे ग्रहणात् प्राक् कोऽपि विभागः नास्ति ग्रहणानन्तरं तु तस्मिन् ग्रहपात्रे यावत् यावान् सोमरसः अस्ति तत् सर्वोऽपि देवतायै तदंशे पृथक् पृथक् ग्रहे वर्तते प्रत्येकम् एकैकस्यापि ग्रहस्य भिन्न भिन्ना देवता वर्तते एवञ्च सः भागः तस्मिन् तस्मिन् ग्रहे विद्यमानः भागः तस्यै तस्यै देवतायै भवति एवं विभागः यदा होमः क्रियते तत्र स्तोत्रं शास्त्रम् अनन्तरं होमः इति आयाति तदा होमकाले अल्पं जुहोति इति वचनात् किञ्चित् प्रक्षिपन्ति अवशेषयन्ति अस्य अवशेषस्य सोमरसस्य भक्षणं भवति गृहे अवशिष्यते चमसहोमाः अपि सन्ति चमसः इति पात्रान्तरं तत्रापि अवशेषस्य भक्षणं वर्तते भक्षणं तु प्रतिपत्तिः अग्रे तस्य विनियोगः इति भवति भाष्यक एवं भवति त्यक्तस्य शेषः तस्य प्रतिपत्तिः सोमरसस्य वा सोमरसस्य दृष्टं किं प्रयोजनम् इत्युक्ते अवशिष्टस्य प्रतिपत्तिः आकीर्णकरता निवर्तकं कर्म अन्यथा तेन अवशेषेण किं कर्तव्यं वर्तते तस्य कथञ्चित् निवारणं कर्तव्यमस्ति एवं ग्रहेषु रसः पूर्णः भवति देवतायै इत्युक्तं वार्तिकपक्षः आसीत् वा भाष्यकारः न अत्र भेदः न ज्ञायते अनुष्ठाने भेदः न ज्ञातुं शक्यते भाष्यमते वार्तिककारमते वा याग अनुष्ठानकाले कोऽपि भेदः न ज्ञातुं शक्यते परन्तु
मानसः कश्चन विशेषः अस्ति। यदा भाष्यकारमतं भवति तदा ग्रहे त्यज्यतां पुरोडाशस्थले शेषात् सृष्टकृते समवद्यते इति यदा सृष्टकृत्यागस्य कृते पुनः अवधानं कर्तव्यं तदा यजमानेन एतद् विधिबलादेव सः देवतायै पूर्वत्यक्तः पुरोडाशः स्वीकर्तव्यः, स्वीकृत्य पुनः देवतान्तराय दातव्यं भवति। वार्तिककारे तन्न कर्तव्यम्। इदं तु बहिः न दृश्यते। अन्यस्यै देवतायै त्यक्तस्य पुरोडाशद्रव्यस्य यजमानः मम भवतु इति स्वत्वेन पुनः पुनः स्वीकारं करोति, अनन्तरम् अन्यस्यै देवतायै तत् ददाति इति अयमेकः कल्पः बहिः न द्रष्टुं शक्यते, परन्तु भाष्यकारमध्ये अधिकः वर्तते। अस्तु, इदानीं प्रकृतम् अनुसरामः। तथा च अत्र द्विर अदृष्टापत्तेः अदृष्टकल्पना द्विरदृष्टकल्पना इति दोषः अस्ति अस्मिन् पक्षे। तर्हि इदमपि त्यज्यते। सामानाधिकरण्येन इति एकः प्रकारः अस्ति। अस्य सामानाधिकरण्येन इति पदस्य एकेन रूपेण इति अर्थः वर्तते। क्वचित् अभेदसम्बन्धेन इति अपि कृतः अस्ति। अभेदसम्बन्धेन तदर्थं तत्र एका पङ्क्तिरपि मुद्रितपुस्तके भवति, न हि यागः सोमो भवितुमर्हति इति, परन्तु सर्वत्र पुस्तके सः पाठः नास्ति। एवञ्च वैयधिकरण्येन इत्यत्र यथा विभिन्नरूपेण इति अर्थः, तथा सामानाधिकरण्येन इत्यस्य समानेन रूपेण यागोऽपि करणं सोमोऽपि करणम् उभयमपि करणं भवतु, करणम् एकत्र भवितुमर्हति। हस्तेन कुठारेण वृक्षं छिनत्ति, किं करणं? कुठारोऽपि करणं हस्तोऽपि करणं, द्वयमपि करणमेव। एकमेव करणम् एकस्यां क्रियायाम् इति नियमो नास्ति। एकमेव कर्म इति अस्ति, परन्तु करणम् अनेकमपि कदाचित् उपयुज्यते, भवितुमर्हति। तद्वत् करणं अनेकं भवितुमर्हति खलु। तदा उच्यते अनयोः करणयोः परस्परं सम्बन्धो नास्ति, उभयोः पृथक् पृथक् भावनायां करणत्वेन अन्वयः उच्यते चेत् विधेयद्वयं लभ्यते। तर्हि विधेयानेकत्वप्रयुक्तवाक्यभेददोषः भवति। तर्हि किं करणीयम्? अन्ततो गत्वा उभयोरपि सम्बन्धः कल्पनीयः। तर्हि विशिष्टं करणीयमस्ति। विशिष्टं क्रियते चेत् इदमेव मया प्रागेव उक्तं, मत्वर्थलक्षणया विशिष्टं क्रियते। अतः कथमपि अत्र मत्वर्थलक्षणां विना वाक्यार्थवर्णनस्य गतिः नास्ति। तस्मात् मत्वर्थलक्षणा पर्याप्तं वा? मया उक्तं किल, एकेन अदृष्टेन यदि कार्यं भवति तर्हि अदृष्टद्वयकल्पनं दोषः। इदानीं सिद्धान्ते किं भवति? सोमेन तु यागः करणीयः, तत्र अदृष्टं न अपेक्षते, दृष्टमेव वर्तते, तत्र अदृष्टं किमपि न कल्प्यते। यागेन स्वर्गो जननीयः, तत्र मध्ये अदृष्टं कल्प्यते। तर्हि एकमेव अदृष्टम्। एकेन अदृष्टेनैव यदा शाब्दबोधः निर्वहति तदानीम् अदृष्टद्वयकल्पनं न न्याय्यम्। मत्वर्थलक्षणाविषयः जातः। अनन्तरम् आख्यातार्थ भावना, भावनया आक्षिप्तः कर्ता इति मीमांसकमतं कथं समीचीनं भवति इति तत् चिन्तनीयम्। अत्र वैयाकरणानाम् अनुशासनविरोधः आयाति। अनुशासनम् एवं वर्तते, लः कर्मणि च भावे चाकर्मकेभ्यः। कर्तरीत्यनुवर्तते अस्मिन् सूत्रे। एवञ्च लः नाम लकाराः सकर्मकेभ्यः धातुभ्यः कर्तरि कर्मणि च भवन्ति, अकर्मकेभ्यः धातुभ्यः कर्तरि भावे च भवन्ति। सर्वेभ्यः धातुभ्यः कर्तरि लकारो भवति इत्यत्र विप्रतिपत्तिर्नास्ति। तर्हि कर्तरि लकाराः भवन्ति इत्यस्य कोऽर्थः? लकारस्य वाच्योऽर्थः कर्ता इत्येव भवति। लकारस्य वाच्योऽर्थः कर्ता।
लकारस्थाने अन्यः आदेशः भवतु नाम, परन्तु सः यः आदेशः वर्तते तस्यापि वाच्योर्थः कर्ता एव, अन्यः न परिवर्तितो भवति। उदाहरणार्थं पचति इति स्वीकुर्मः पदम्। अयं पच धातोः परः लट् लकारो वर्तते। अस्य लकारस्य स्थाने अस्माकं विवक्षानुसारेण प्रथमपुरुष एकवचनं कृतमस्ति, तेन पचति इति रूपं सिद्धम्। अत्र पचति इत्यत्र तिप्रत्ययेन पाकस्य कर्ता अवगम्यते। अतएव पचति इति अस्माभिः उच्यते चेत् श्रोता झटिति कः पचति इति पृच्छति वा? पचति इत्युक्ते तावन्मात्रम् एकेन श्रुतं। कः पचति इति सः पृच्छति। प्रश्न तस्य जिज्ञासा कर्तृविशेषे। कर्तृविशेषजिज्ञासां प्रति कर्तृसामान्यज्ञानं कारणं। सामान्येन कर्ता ज्ञातश्चेत् अनन्तरं सः कः कर्ता भवति, सः अत्र कः इति विशेषजिज्ञासा भवितुम् अर्हति। तर्हि पचति इत्यत्र ति इति आख्यातप्रत्ययेन कर्ता सामान्यतः अवगतः, सः कर्ता कः इति अग्रे कः पचति इति प्रश्नः उपपन्नः। एतदनुसारेण वैयाकरणमतं दृढीभवति। आख्यातार्थः कर्ता इतोपि दृढीकर्तुं शक्यते। सूत्रम् एवं वर्तते, युष्मद्युपपदे किं युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः अस्मद्युत्तमः शेषे प्रथमः। अस्मद्युत्तमः शेषे प्रथमः सर्वत्रापि समानाधिकरणे इति अनुवर्तते। शेषे प्रथमः इत्यस्य नापेक्षा इत्यपि उच्यते, परन्तु अस्मद्युत्तमः इति सूत्रे तु वर्तते। अस्तु, कः सूत्रार्थः? युष्मदि इत्युक्ते युष्मच्छब्दे इत्यर्थः। युष्मच्छब्दे उपपदे समानाधिकरणे इति अस्ति। तेन समानाधिकरणम् आख्यातेन तिङ् प्रत्ययेन युष्मच्छब्दः समानाधिकरणः भवति चेत् तदा युष्मच्छब्दः वर्तते चेत् तदानीं भवति मध्यमपुरुषः प्रयोक्तव्यः। सा कर्ता वा कर्म वा इति किमपि नोक्तम्, ऊहं भवतु। इदानीं त्वम् इति कर्ता विवक्षितश्चेत् कर्तरि प्रयोगः पच धातोः करणीयः, तदा त्वं पचसि इत्येव वक्तव्यम्। अहं पचामि इत्येव वक्तव्यम्। अत्र त्वम् अहम् इति पदयोः पचसि पचामि अत्र आख्यातं वर्तते खलु। उभयोरपि अर्थयोः अभेदो वर्तते, तदा एव सामानाधिकरण्यं स्यात्। कर्तरि एवं यथा वर्तते तथा कर्मण्यपि भवितुमर्हति। त्वं दृश्यसे, अहं दृश्ये। दृश्यते इत्यस्य दृश्ये इति उत्तमपुरुषे भवति। त्वं दृश्यते, त्वं पदेन सामानाधिकरणं वर्तते। इदम् अन्यैरपि स्वीकर्तव्यं, यतः अत्र कर्म यदा उच्यते कर्मैव त्वं पदार्थः। दृश्यते इति लकारेण यत् कर्म उच्यते तत् कर्म भवति त्वं पदेन उच्यमानं। लकारेण सामान्यतः उच्यते, त्वम् इति तु विशेषतः कथ्यते। उभयोः अभेदः अस्ति, अत एव मध्यमपुरुषः। तो अहं दृश्ये इत्यत्रापि अभेदो वर्तते, अत एव कर्मणः अहं पदार्थस्य च अभेदो वर्तते इति कृत्वैव उत्तमपुरुषः भवति। तर्हि लकारार्थः यदि कर्ता कर्म इति न स्यात् तर्हि त्वं पदेन अहं पदेन च कथं समानाधिकरण्यं भवितुमर्हति? उत्तमपुरुष मध्यमपुरुषव्यवस्था कथं वा स्यात्? तस्मात् लकारार्थः कर्ता कर्म इति पाणिन्या यथा अनुशिष्टं तदेव समीचीनमस्ति खलु। अपरोपि एकः दोषः एवमस्ति, यदा आख्यातेन कर्ता नाभिधीयते तादृशवाक्यप्रयोगे कर्तरि कर्तृकरणयोस्तृतीया इति तृतीया भवति। तृतीया प्रयोगः तत्र साधुः।
देवदत्तेन ओदनः पच्यते पच्यते इति यदा भवति देवदत्तेन इति भविष्यति त्वया ओदनः पच्यते त्वया इति अस्ति मया ओदनः पच्यते सर्वत्र तृतीया अस्ति आख्यातेन कर्ता नाभिहितश्चेत् कर्तरि तृतीया भवति इति अस्माभिः अवगम्यते मीमांसकमते किं भवति आख्यातार्थः कर्ता न भवति तर्हि कर्ता आख्यातेन अभिहितो न जातः कुत्रापि नाभिहितः कर्मणि प्रयोगे कर्तरि प्रयोगे कुत्रापि आख्यातेन कर्ता तु नैव अभिहितः अस्ति तर्हि कर्तरि प्रयोगे अपि अनभिहिते कर्तरि कर्तृकरणयोस्तृतीया इति सूत्रविहिता तृतीया स्यात् तर्हि किं स्यात् देवदत्तेन पचति देवदत्तः पचति इत्यत्र देवदत्तेन पचति इति अनिष्टप्रयोग आपत्तिरूपः दोषः वर्तते अतिदोषः उक्तः चत्वारः उक्तः सर्वेषां परिहारोऽपि वक्तव्यः इतोपि एकः दोषः मीमांसकमते भावना नाम कृतिः एव खलु तर्हि कृतिः एव आख्यातप्रत्ययवाच्या इति भवतां मतम् अस्ति तर्हि कर्तृप्रतीतिः कथं वाक्ये तदा वक्तव्यम् अर्थात् शब्दात् कृतिरेव प्रतीयते भावना एव प्रतीयते भावना तु कस्मिंश्चित् कर्तरि एव तिष्ठति खलु इति कृत्वा अर्थात् कर्तारं बोधयति इति वक्तव्यं किञ्चित् शब्दात् अवगम्यते किञ्चित् अर्थात् अवगम्यते खलु एवञ्च अर्थात् अवगम्यते इति वक्तव्यम् अर्थात् अवगतस्य पुनः शाब्दत्वसिद्ध्यर्थं लक्षणापि वक्तव्या शब्दस्य अथ च आक्षिप्तः कर्ता इति यदा उच्यते तदा कर्त्रा विना भावना अनुपपन्ना येन विना यद् अनुपपन्नं तत् तेन आक्षिप्यते वैयाकरणाः अपि वदन्ति लोके प्रसिद्धिः कर्तारं विना भावना अनुपपन्ना तस्मात् कर्ता भावनया आक्षिप्यते इति अस्ति तर्हि वयं पृच्छामः कर्मकारकं विनापि भावना अनुपपन्ना अस्ति अतः कर्मकारकमपि आक्षिप्यताम् अस्तु आक्षिप्यते चेत् को दोषः यथा आक्षिप्तः कर्ता लकारस्य वाच्यार्थो न भवति तथा आक्षिप्तं कर्म द्वितीयायाः वाच्यं न भवितुमर्हति एवमेव करणकारकं यद्यत् कारकम् अपेक्षितमस्ति येन येन कारकेण विना अनुपपत्तिरस्ति तत्सर्वमपि भावनया आक्षेप्तुं शक्यते आक्षेपेण लब्धुं शक्यते इति कृत्वा एव सः तत्तत् कारकं तत्तद् विभक्तेः वाच्यार्थः भवितुं नार्हेत् शब्दवाच्यः अर्थः न स्यात् तत्तत् कारकम् एवं बहवः दोषाः आयान्ति समीचीनमित्येव भाति खलु दोषकथनं सम्यगेव कृतम् इदानीं मीमांसकाः एवं वदन्ति एतदिदं नास्ति भवद्भिः उक्ताः सर्वेपि दोषाः अस्माभिः परिहर्तुं शक्यन्ते परन्तु वाच्यवाचकभावस्तु भवद्भिः न निर्णयः वैयाकरणैः अस्माभिर्निर्णीयते शब्दस्य कः वाच्यः अर्थः इति वैयाकरणैः न निर्णयः कश्शब्दः अस्मिन् अर्थे साधुः तत्र अधिकारः वैयाकरणः शब्दस्य वाच्यार्थः कः इति तु तैर्न वक्तव्यम् घटशब्दस्य कोऽर्थः इति व्याकरणानुसारेण उच्यताम् इत्युक्ते वक्तुं शक्यते वा पाणिनिना प्रयुक्तमस्ति कर्मणि घटोऽठच् कर्मणि घटः अठच् कर्मणि घटः कर्मठः इति कर्मठः इति रूपसिद्ध्यर्थम् इदं सूत्रं प्रणीतं किमुक्तं कर्मणि घटः
अत्र घटः इत्युक्ते घटते इति घटः प्रवर्तते इति तस्य अर्थः। हा, घटशब्दस्य अर्थः कम्बुग्रीवादिमान् घटः इति पाणिनिना कुत्र उक्तं, कुत्रापि नोक्तमस्ति। एवञ्च कस्य पदस्य कोऽर्थः किं कः वाच्योर्थः इति ज्ञानाय इदं शास्त्रं नास्ति। वाच्यवाचकभावः प्रागेव सिद्धः वर्तते। अस्मिन् वाच्ये अर्थे अयं शब्दः साधुः वा न वा तत्कथनमेव वैयाकरणानां कार्यं वर्तते। अतः अस्मिन् विषये भवतां श्रमो मास्तु इति वयमेव न्यायेन कल्पयामः। तत्र वाच्यवाचकभावः कथं कल्पनीयः इत्युक्ते अनन्यलभ्यशब्दार्थः। अयं मीमांसान्यायः। यः अर्थः शब्दस्य तस्मिन्नर्थे शक्तिकल्पनां विना न शब्दात् अवगन्तुं शक्यः भवति तस्मिन्नर्थे एव शक्तिः कल्पनीया। तद् अहं वदिष्यामि। तस्य विरोधं विना अर्थवर्णनं वयं करिष्यामः। किं न कर्तव्यमिति न कर्तव्यं, परन्तु एतादृशे अर्थे अयं लकारः एवं साधुः इति कथनार्थं तु कर्तव्यमेव, तत्र दोषः नास्ति। स्वीकुर्वन्ति वैयाकरणाः अपि एवमेव। अत्र अनन्यलभ्यः शब्दार्थः इति न्यायः वर्तते। न्यायसहित अन्वयव्यतिरेकाभ्यां शब्दार्थनिर्णयो यस्मात् शब्दात् यः अर्थः नियमेन प्रतीयते अन्यतः लभ्यस्तु न भवति तस्य शब्दस्य वाच्यार्थः इति निर्णयं वर्तते। तर्हि यदा आख्यातश्रवणं भवति, आख्यातघटितवाक्यं वयं शृणुमः, तदानीम् आख्यातात् अस्माकम् अवश्यं भावनाप्रतीतिः अस्ति। पचति इत्युक्ते पाकानुकूलकृतिः प्रवर्तते इति अवगम्यते। कः करोति इति न ज्ञायते चेदपि काचन कृतिः कस्यचित् सकाशे वर्तते इति तु वयम् अवगच्छामः, कृतिः प्रतीयते। एवञ्च भावनायाः प्रतीतिः अवश्यं वर्तते। अथ च कृतिमान् कर्ता भवति, कृतिमान् वाच्यार्थः भवतु वा कृतिर्वाच्यार्थो भवतु वा शब्दस्य इति विचारे लाघवं गौरवमपि परिशीलयामश्चेत् कृतिमान् यदि वाच्यार्थः तदानीं शक्यतावच्छेदकं कृतिः भवति। कृतिस्तु भिन्नभिन्ना वर्तते इति कृत्वा पुनः शक्यतावच्छेदकतावच्छेदकं कृतित्वम् इति स्वीकर्तव्यम्। ನಮ್ಮ नैयायिकाः आगच्छन्ति। सर्वासां कृतीनाम् एकीकरणार्थं तत्र सर्वत्र विद्यमानं यत् कृतित्वं वर्तते जातिः तत् शक्यतावच्छेदकतावच्छेदकत्वेन स्वीकर्तव्यम्। केवलं शक्यतावच्छेदकेन पर्याप्तं न भवति। यथा कृतिः भिन्नभिन्ना, का कृतिः इति प्रश्ने कृते सर्वाः कृतयः स्वीकर्तव्याः, श्रमः भविष्यति। अस्तु, यदि कृतिः वाच्यार्थः इति उच्यते तदा शक्यतावच्छेदकं साक्षात् कृतिः। अक्षरद्वयेपि कृतित्वपर्यन्तं तु अनुधावनम् अस्ति एव। तर्हि कुत्र लाघवं? कृतिः शक्या, शक्यतावच्छेदकं कृतित्वम् इति उच्यते चेत् लाघवम्। इदानीं कृतित्वं स्वरूपतः शक्यतावच्छेदकम्, अतः शक्यतावच्छेदकतावच्छेदकं नास्ति, नापेक्षितं। अतः लाघवम् अस्मिन् पक्षे अस्ति। अथ च कृतित्वं जातिर्भवति शक्यतावच्छेदकं, जाते स्वरूपतः भानं वर्तते। जातिविशिष्टवाचकाः ये शब्दाः सम्मताः सन्ति ते सर्वेपि जातौ शक्ताः इति आकृत्यधिकरणन्यायः वर्तते। जातिविशिष्टव्यक्तिवाचकत्वेन परेषां सम्मताः शब्दाः मीमांसायां जातौ शक्ताः भवन्ति, व्यक्तौ व्यक्तेर्लक्षकाः भवन्ति इति वर्तते। तर्हि तत्र विशिष्टशक्तपदस्य विशेषणे शक्तिः इत्येव खलु न्यायः आगच्छति। तर्हि अत्रापि कृतिमति यदि भवद्भिः शक्तिरुच्यते तर्हि अस्माभिः कृतौ शक्तिरेव वक्तव्या। तर्हि कृतिरेव
आख्यातपदस्य वाच्यार्थः इति निर्णीतम्। कृतिः वाच्यार्थः इति जातं चेत् तदा कर्तरि शक्तिबोधकम् इति भवद्भिः यत् अनुशासनं कृतं तस्य अनुशासनस्य कर्तरि शक्तिबोधकत्वं नास्ति। तत्र कर्तरि शक्तिः इति पदं नास्ति पाणिनिसूत्रे। कर्तरि लकारः इत्येव अस्ति। कर्तरि इति सप्तम्यन्तं वर्तते, सप्तमी वाच्यवाचकभावमेव वदति इति नास्ति। पश्यतु, गङ्गापदस्य तीरे लक्षणा इति प्रयोगः समीचीनः वा? तीरे सप्तमी प्रयोगः अस्ति। तर्हि गङ्गापदस्य तीरे शक्तिः इति वा? सप्तमी प्रयोगः भवति, शक्तिः इति अर्थो भवति वा? न भवति। एवं लकारः कर्तरि भवति। गङ्गायां घोषः इति वाक्ये गङ्गापदं तीरे वर्तते इत्युक्ते तीरवाचकः इति तीरवाचकम् इति तु अर्थः नास्ति। तीरलक्षकम् अपि तथा वक्तुं शक्यते। एवमेव अत्रापि कर्तरि इत्युक्ते कर्तरि लकारः वर्तते। सा वृत्तिः शक्तिवृत्तिः इति न। न्यायविरोधात् लक्षणावृत्तिरस्ति। कुत्र वर्तते अनुशासनविरोधः? अस्ति। लक्षितेन अर्थेन सह सामानाधिकरण्यम् आदाय देवदत्तः पचति, त्वं पचसि, अहं पचामि, युष्मद्युपपदे समानाधिकरणे इत्यादि सूत्राणामपि सर्वत्र योजनं सम्भवति। इतः परं प्रायेण लक्षणया कर्ता अभिहितः इति कृत्वैव कर्तृकरणयोस्तृतीया इति तृतीया तत्र न भवति कर्तरि प्रयोगे। अभिधानम् उभयसाधारणं। तत् शक्त्या वा भवतु लक्षणया वा भवतु कयाचित् वृत्त्या अभिधानं भवितुमर्हति। बोधनम् इत्येव अभिधानम् इत्यस्य अर्थः। एवं तर्हि अभिधानमिति अभिधावृत्तिः इति यदा उच्यते तदा लक्षणा व्यावृत्ता वृत्तिः। अर्थात् अभिधानम् इति यदा उच्यते लक्षणया अभिधानम् इत्यपि उच्यते। एवञ्च तत्र अभिधानं बोधनं, कयाचित् वृत्त्या बोधनं। वृत्त्या बोधनमस्ति चेत् तदानीम् अभिहितं तद्भवति। अथ च अनभिहिताधिकारे या विभक्तिः विहिता सा विभक्तिः तत्र न आयाति। एवञ्च कर्तुः लक्षणया अभिधानं वर्तते, लक्षणापि नास्ति चेत् अनभिधानं भवति। लक्षणया अभिधानम् अस्ति चेत् पर्याप्तम्। अनभिहिते कर्तरि विहिता तृतीया कर्तरि प्रयोगे नागच्छति। तो दोषः नास्ति। सर्वोऽपि दोषः प्रकटः। कोऽपि दोषः इदानीं वैयाकरणोक्तः नावशिष्यते इति कृत्वा सर्वम् अनया रीत्या एव अस्माभिः वारयितुं शक्यते इति कृत्वा आक्षेपलब्धः कर्ता इति पक्षस्यापि समर्थनम् अस्ति। एवञ्च आक्षेपलब्धः यः कर्ता सः केवलम् आक्षेपलभ्यः इत्येव न, तस्य उपस्थित्यर्थम् आक्षेपः, परन्तु तत्र शब्दस्य लक्षणावृत्तिस्तु अवश्यं स्वीकार्या। तदा एव शाब्दबोधे विषयत्वं भविष्यति। लक्षिते अर्थे इतरपदार्थान्वयः भवति खलु। तथा शक्तिविषये, तस्य तु शक्तिविषये एव, लक्षणाविषये न। गङ्गायां पुरुषः इति उच्यते चेत् तीरे लक्षणा इति वदामः। गङ्गायां मत्स्यः इति उच्यते चेत् प्रवाहः इति वदामः। अतः भिन्नभिन्नस्तरेषु एव शक्तिः लक्षणा इति अस्ति। परन्तु अत्र पचति इति उच्यते चेत् कर्तृत्वं लक्षितम्। एवं भावना तु शक्त्यः कर्ता लक्षितः, भावना तु शक्ता भवति। एवम् एकेन प्रयोगेन वयमपि समीचीनः। शास्त्रकारैः समीचीनः प्रश्नः। सकृदुच्चरितः शब्दः सकृदेवार्थं गमयति इति एकः न्यायः वर्तते। एकस्मिन् वाक्ये एकः शब्दः प्रयुक्तः,
तर्हि सः शब्दः एकया वृत्त्या एकमर्थं बोधयति। अयमेव भवताम् अभिप्रायः। यदि शक्तिवृत्त्या अर्थं बोधयति तदा शक्यार्थः, लक्ष्यवृत्त्या अर्थं बोधयति चेत् लक्ष्यार्थमेव एकं बोधयेत्, न तु युगपदेव शक्त्या एकमर्थं लक्षणया अपरमर्थम् इति अर्थद्वयं बोधयेत्। तत् कथं सम्भवति इति एतेषां प्रश्नः वर्तते। तत्र मीमांसकाः इदं वदन्ति, सकृदुच्चरितशब्दः सकृदेवार्थं गमयति इत्यत्र अर्थगमनं नाम शाब्दबोधः स्वीकर्तव्यः, न तु उपस्थितिः। सत्यं सत्यं, तेन किं भवति इति पश्यामः। सकृदुच्चरितशब्दः एकं शाब्दबोधं जनयति, तस्मिन् शाब्दबोधे प्रायेण एकः शक्यार्थो वा लक्ष्यार्थो वा विषयो भवेत्, परन्तु यत्र कुत्रापि एकस्मिन्नेव शाब्दबोधे विवक्षानुसारेण शक्यार्थः लक्ष्यार्थः इति द्वयमपि वृत्तिद्वयेन उपस्थापितोऽप्यर्थः विषयी भवति चेदपि अस्य न्यायस्य विरोधो नास्ति, यथा शाब्दबोधः एकः इति कृत्वा। एवञ्च तात्पर्यानुसारेण तद्वक्तव्यम्। एकम् उदाहरणं वदामि। गङ्गायां मत्स्यघोषौ स्तः इति एकं वाक्यं उदाहृतम्। अस्मिन् वाक्ये गंगा इति पदम् एकवारमेव अस्ति, मत्स्यघोषौ स्तः इति अस्ति। तर्हि मत्स्योऽपि वर्तते घोषोऽपि वर्तते, परन्तु मत्स्यः जले वर्तते, घोषः तीरे वर्तते। तर्हि एकेन अनेन पदेन गङ्गापदेन तीरमपि उपस्थापनीयमस्ति, जलमपि नदी अपि उपस्थापनीया वर्तते। तर्हि किं करणीयम्? उभयम् उपस्थाप्यताम् विभिन्नया वृत्त्या, परन्तु बोधः शाब्दबोधः एकः भवति चेत् विरोधो नास्ति। एकं पदमस्ति, एकया वृत्त्या अर्थम् उपस्थाप्य एकं शाब्दबोधं जनयति, अन्यया वृत्त्या पुनः शाब्दबोधान्तरं जनयति चेत् तदानीं दोषः। परन्तु एकस्मिन्नेव शाब्दबोधे वृत्तिद्वयेन उपस्थित अर्थद्वयं यदि भासते तदानीं अस्य दोषः नास्ति। दोषः इति वक्तुं न शक्यते। एवञ्च अत्र भावना, शक्त्या उपस्थिता भावना, अथ च लक्षणया उपस्थितः कर्ता, एतत् उभयमपि एकस्मिन्नेव शाब्दबोधे विषयः इति कृत्वा कोऽपि दोषः नास्ति इति वयम्। समीचीनम्। पचति इत्यत्र सम्यक् भवति। करोति इत्यत्र किं वक्तव्यं? यतः कृति धातोरेव कृतिः इति अर्थः अस्ति, कृत्यनुकूला कृतिः इति ति प्रत्ययस्य अर्थः वक्तुं न शक्यते। अतः एतादृशस्थलेषु एवमेव अत्रैव न जानाति, इच्छति इत्यादि स्थलेपि तत्र आख्यातस्य लक्षणया आश्रयत्वम् अर्थः इति एकः पक्षः। आख्यातस्य आश्रयत्वम् अर्थः लक्षणया, न तु शक्त्या। अन्येषां पक्षे, पार्थसार्थमिश्राणां पक्षे तु कृतित्वेन कृतिः आख्यातार्थः न, किन्तु व्यापारत्वेन व्यापारः आख्यातार्थः भवति। यदा व्यापारत्वेन व्यापारः आख्यातार्थः तदा कृतिरपि अन्य पाकादि अनुकूल व्यापारत्वेन आख्यातार्थो भवितुमर्हति। कृतिः यदा धात्वर्थः अस्ति तदा तदनुकूलः अपरः अपि आश्रयत्वरूपः एकः व्यापारः अत्र अस्ति। अयं कृतिं धारयति, यदि अयं नेच्छति तदा अस्मिन् कृतिः न उत्पद्यते खलु। एवञ्च कृतिमयम् उत्पादयति स्वस्मिन्, प्रयत्नं करोति यः, प्रयत्नं करोति इति उच्यते खलु। कृतिं सः उत्पादयति, तस्मिन् कर्तरि अपि प्रयत्नोत्पत्त्यनुकूलः कश्चन व्यापारः अस्ति, व्यापारसामान्यः। तर्हि ज्ञानरूपः, इच्छारूपः कोऽपि व्यापारः कृत्यनुकूलो वर्तते, तदा स एव तत्र आख्यातार्थः इति पार्थसारथि मिश्राणां मतं वर्तते।
धात्वम् आख्यातजं नाम इति धात्वस्य एव आख्यातशब्दः अपेक्षितः इति आक्षिप्तः एवमस्ति। पारिभाषिकं पारिभाषिकम् एकस्य शब्दस्य क्वचित् वाक्ये शक्तिवृत्त्या अर्थम् अभिप्रेत्य प्रयोगः, अपरत्र लक्षणावृत्त्या अर्थम् अभिप्रेत्य प्रयोगः इति वयं पश्यामः। सर्वम् आख्यातजं नाम, नामानि आख्यातजातानि एवं वर्तते। तादृशस्थले आख्यातशब्देन धातुः उच्यते। सर्वमपि नाम कस्मात् तत्र प्रकृतिप्रत्ययविभागः क्रियते चेत् औणादिकन्यायेन तत्र कश्चन भागः धातुः भवति, कश्चन भागः प्रत्ययः भवति। औणादिप्रक्रियायाम् एवमेव इत्थं रूपं किञ्चित् स्यात्, तत्र प्रकृतिप्रत्ययविभागः कल्पनीयः, कार्याद् विद्यात् अनुबन्ध्यम् एतत् शास्त्रम् उणादिषु इति वर्तते। तत्र किं गुणः अपेक्षते इत्यादिकं यत् कार्यम् अपेक्षितं तदनुसारेण प्रत्यये अनुबन्धः योजनीयः, एवं क्रियते। सर्वत्र धातुः कश्चन तिष्ठति इदमस्ति। परन्तु आख्यातजातम् इत्यत्र अस्मिन् वाक्ये आख्यातशब्देन धातुरुच्यते यथा, तद्वदेव मीमांसकानाम् अपि आख्यातपरतन्त्रं नाम इति व्यवहारः क्रियते। अत्र न्यायप्रकाशेऽपि आगच्छति। राजसूयपदम् आख्यातपरतन्त्रं, दर्शपूर्णमासपदं तु न आख्यातपरतन्त्रम् इति विवेचनं क्रियते खलु। अत्र आख्यातपदेन धातुरेव विवक्ष्यते। राजा राजसूयेन स्वराज्यकामो यजेत इति वाक्ये यज धातुः अस्ति। यज धातुना यः अर्थः उच्यते स एव अर्थः राजसूयपदेनापि वक्तव्यः अस्ति। यज धातुना कः अर्थः उच्यते? प्रकरणे ये यागाः विहिताः सन्ति, इष्टि पशु सोमयागाः, ते उच्यन्ते, तर्हि राजसूयशब्दोऽपि तेषामेव नामधेयम्। अत्र आख्यातपरतन्त्रम् इति प्रयोगः अस्ति। तत्र आख्यातशब्देन धातुरेव उच्यते। एवञ्च आख्यातशब्दस्य लक्षणया आख्यातान्तम् इति अर्थं स्वीकृत्य धातुपरत्वम् स्वीकर्तव्यमस्ति। परन्तु प्रचुरप्रयोगात् भावप्रधानमाख्यातम् इत्यत्र आख्यातशब्दस्य प्रत्यये एव शक्तिः स्वीकार्यते। एवञ्च तिङ् प्रत्ययः यः अस्ति सः आख्यातशब्दस्य शक्यार्थः। यदि तत्रापि धातुः इति अर्थः स्वीक्रियते तर्हि नामाख्याते चोपसर्गनिपाताश्च इत्यादि विभागः यत्र क्रियते तत्र आख्यात इत्यस्य उदाहरणं यजति पचति इत्यादिकं नोच्येत। यागः पाकः एवमेव वक्तुं शक्यते खलु। एवं वक्तुं शक्यते, धातुरेव खलु, धातुस्तत्रापि अस्ति। यागः पाकः इत्यत्र धातुरस्ति, परन्तु तन्न आख्यातं। यजति इत्युक्ते आख्यातं। तर्हि अन्वयव्यतिरेकाभ्यां भवन्तः पश्यन्तु, तिङ् प्रत्ययः यत्र अस्ति तत्रैव आख्यातपदं प्रयुज्यते। तर्हि आख्यातशब्दस्य मुख्यार्थः भवति तिङ् प्रत्ययः। तत्सम्बन्धात् धातौ अपि आख्यातशब्दः प्रयुज्यते लक्षणया। गङ्गाशब्दस्य तीरे यथा लक्षणया प्रयोगः तद्वत् इति क्रमः। भावप्रधानम् आख्यातम् इत्यत्रापि आख्यातशब्देन यदि लक्षणया धातुः इति अर्थः उच्यते तदा प्रकृतिप्रत्ययौ सहार्थं ब्रूतः इति अनुशासनस्य बाधः कर्तव्यो भवति इति खण्डदेवाचार्याः निरूपयन्ति। आख्यातपदस्य प्रत्ययार्थः इति अर्थं स्वीकृत्य भावना तत्र प्रधानभूता। प्रत्ययार्थाः अनेके सन्ति, तेषां मध्ये भावना प्रधानभूता विशेषभूता इति उच्यमाने प्रकृतिप्रत्ययौ सहार्थं ब्रूतः इति अस्य संकोचः न करणीयो भवति, तस्य बाधा न कर्तव्यो भवति इति लाभः वर्तते इति निरूपणम्। अस्तु, आख्यातार्थः समाप्तः। अनन्तरं आख्यातार्थः भावना इति स्वीकारे कृत्प्रत्ययानां तर्हि कः अर्थः स्वीक्रियते? कर्ता कर्म इति
तर्हि लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रे कर्तरि इति पदं नास्ति। तत्तु कर्तरि कृत् इति सूत्रात् उपतिष्ठते अत्र। तत्र कर्तरि इति पदस्य कर्तर्थकत्वं स्वीकारे तस्य अनुवृत्तिः अस्मिन् सूत्रे अस्ति चेत् अत्र भावप्रधाननिर्देशः कुतः स्वीकर्तुं शक्यते? भावप्रधाननिर्देशः मास्तु, न कर्तरि लक्षणः। तदेव लक्षणायां कर्तृत्व इति कर्तृत्वं नाम व्यापारः भावना इति उच्यते। तर्हि तत्रापि तथा करणीयं, यतोहि तत्र अनुवृत्तिः अस्ति चेत् तन्निर्देशः तत्रापि स्यात्। समीचीनम्। अस्य अभिप्रायः मया ज्ञातः। कर्तरि कृत् इति अस्मिन् सूत्रे कर्तरि इति या सप्तमी अस्ति तया सप्तम्या वाच्यवाचकभावः एव बोध्यते। तर्हि तदेव कर्तरि इति पदम् अस्मिन् सूत्रेऽप्यनुवर्तते चेत् अत्रापि वाच्यवाचकभावः एव बोधनीयः खलु तया सप्तम्या इति। तथा नियमो नास्ति। अनुवृत्तं यत् पदमस्ति तत्र क्वचित् अर्थाधिकारः क्वचित् शब्दाधिकारः इति वैयाकरणानां सिद्धान्तो वर्तते। एवञ्च अस्मिन् सूत्रे कर्तरि इति प्रातिपदिकस्य तु अर्थः तथैव अस्ति, परन्तु सप्तम्याः अर्थः वाच्यवाचकभावः इति न स्वीकर्तव्यः, तस्मात् विरोधाः। कदाचित् एका एव विभक्तिरस्ति, परन्तु एकस्याः एव विभक्तेः अर्थद्वययोजनावसरे अर्थभेदः कल्प्यते। आदेशप्रत्यययोः इति एकं सूत्रं वर्तते। आदेशप्रत्यययोः किं करोति इदं सूत्रम् इति ज्ञायते वा? किं करोति? षत्वं। सकारः षत्वं क्रियते। कस्य षत्वं विधीयते? सकारस्य। सहे सः इत्यस्मात् सः इति अनुवर्तते, तस्य सकारस्य। इन् कवर्गाभ्यां परस्य सकारस्य अनेन सूत्रेण षत्वं विधीयते। परन्तु आदेशप्रत्यययोः इति वर्तते। सः सकारः आदेशप्रत्यययोः सम्बन्धी भवेत्। कीदृशसम्बन्धः विवक्ष्यते? आदेशः इत्यत्र तु समग्रः सः आदेशः भवेत्। प्रत्ययः इति यदा उच्यते तदा प्रत्ययस्य अवयवः भवेत्, न तु प्रत्ययरूपः सकारः इति। एका एव षष्ठी अस्ति आदेशप्रत्ययोः इति, परन्तु तस्य विषयभेदः कृतः खलु। तद्वदेव कर्तरि इति वस्तुतः कर्तरि इति सप्तम्याः वाचकवाचकभावो वा लक्षणलक्षणभावो वा किमपि नास्ति, कोऽपि अर्थः नास्ति। उभयत्रापि साधारणी भवति सप्तमी। अस्माभिः तत्र सति संभवे शक्तिः इति कृत्वा शक्ति वाच्यवा बोध्य विषय सप्तमी एव सा। या सप्तमी अत्र प्रयुक्ता अस्ति कर्तरि इति, सा केवलं विषयसप्तमी। विषयसप्तमी इत्युक्ते बोधस्य विषयो भवति कर्ता इति तावानेव अर्थः। तया वृत्त्या बोधस्य विषयो भवति इत्यत्र तु अस्माकं न्यायः एव शक्तिः। तस्मात् तस्मिन् सूत्रे सति संभवे शक्तिवृत्ति स्वीकार्या इति कृत्वा कर्तरिकृत इत्यत्र तथा अङ्गीकृतं। परन्तु लःकर्मणि च इति सूत्रे कर्तरिशक्तिः अङ्गीक्रियते चेत् अन्ये दोषाः आयान्ति इति कृत्वा तत्र कर्तरि इति लक्षणया बोध्ये कर्तरि इति स्वीकुर्मः। एवमेव वर्तते। इतोपि एकः न्यायप्रकाशे विचित्रः अर्थः कृतः, सः मया नोक्तः। कर्तरि इत्यादौ द्वेकयोर्द्विवचनैकवचने इत्यनेन एकवाक्यतां कृत्वा कश्चन अर्थः उक्तः। तस्य बोधनेपि कश्चन क्लेशः अस्ति इति कृत्वा मया सः त्यक्तः। इदानीं पृषदाज्यं वर्तते, जातं वा? पृषदाज्ये नानुयाजान् यजति। किञ्चित् समयः अस्ति वा? क्लेशः इति नास्ति, एकादशवादनं जातम् इति वदामि अहम्। पृषदाज्ये नानुयाजान् यजति। अत्र किं विधीयते?
न अत्र आगच्छति। प्रश्नकरणेन किञ्चित् व्युत्पादनं भवति। अत्र आगच्छतु, अत्रैव उपविशतु। ऋषदाज्ये नानुयाजामीजति इदं वाक्यं कस्य उदाहरणतया स्वीकृतं ग्रन्थकारैः? प्रकरणनिरूपणावसरे इदं वाक्यम् अस्ति। प्रकरणे इत्युक्ते अवान्तरप्रकरणनिरूपणावसरे अस्ति वा अवान्तरप्रकरणे अस्ति न तथा अस्ति वा? एवमस्ति, प्रकरणं प्रकृतौ एव विनियोजकं, विकृतौ क्वचित् विनियोजकं भवति इति निरूपणम् एकं प्रस्तुतमस्ति। कुत्र विकृतौ विनियोजकं भवति? प्रकरणं प्रायेण विकृतौ प्रकरणं विनियोजकं न भवति। कथं न भवति इत्युक्ते प्रकरणेन विनियोगस्थले ययोः परस्परं सम्बन्धो बोधनीयः उभयोः आकाङ्क्षा अपेक्ष्यते। एकत्र इति कर्तव्यताकाङ्क्षा, अपरत्र उपकारकाकाङ्क्षा, तदा एव उभयोः सम्बन्धः भवेत्। समीचीनं वा? प्रकृतौ दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति यदा विधिः अस्ति, तत्र इति कर्तव्यताकाङ्क्षा तिष्ठति। अपरत्र प्रयाजादिविधिषु उपकार्याकाङ्क्षा, उपकारकाकाङ्क्षा इति तु विकृतौ वक्तव्यमस्ति, उपकार्याकाङ्क्षा इति वक्तव्यम्। यत्र उपकार्याकाङ्क्षा वर्तते, मया कस्य उपकारः करणीयः, तत्र उपकारकाकाङ्क्षा इति कर्तव्यताकाङ्क्षा वर्तते। तर्हि उभयोः सम्बन्धः भवति प्रकरणेन प्रयाजादीनां दर्शपूर्णमासे यागान् दत्तम्। एवमेव सिद्ध्यति खलु। विकृतौ किं भवति? विकृतियागस्य या भावना वर्तते तस्याः इति कर्तव्यताकाङ्क्षा तु भवति इति कर्तव्यताकाङ्क्षा, परन्तु अत्र इति कर्तव्यताकाङ्क्षायां तस्याः पूरणार्थं मार्गद्वयम् अस्ति। विकृतिस्थले प्रकृतितः अतिदेशेन प्राप्तानि प्राप्ता इति कर्तव्यता एका, स्वसन्निधौ एव विहिता काचन इति कर्तव्यता, नूतनाङ्गानि। तयोर्मध्ये कस्य प्रथमम् अन्वयः भवतु इत्युक्ते क्लिप्तकल्पयोर्मध्ये क्लिप्तोपकारस्य प्राबल्यम् इति कृत्वा आतिदेशिक इति कर्तव्यतया एव आकाङ्क्षा पूर्वते। यदा सा आकाङ्क्षा समाप्ता, इतः परं विकृतौ विहितानि नूतनान्यङ्गानि यानि सन्ति तेषां तत्र अन्वयः न भवितुमर्हति। सा आकाङ्क्षा नास्ति, आकाङ्क्षा तु पूरिता। विकृतौ नूतनविहितपदार्थानां तु आकाङ्क्षा वर्तते, मया कस्य उपकारः कर्तव्यः इति आकाङ्क्षा अस्ति, परन्तु विकृतेः कथं विकृतिभावनायाः कथं भावाकाङ्क्षा नास्ति। अतः किं करणीयम्? उभयत्र आकाङ्क्षा न तिष्ठति, अन्यतराकाङ्क्षा एव वर्तते इति कृत्वा स्थानप्रमाणेन विनियोगः। पुनः उत्थाप्य स्थानेन प्रकरणं कल्प्यते, स्थानप्रमाणेन पुनः तत्र आकाङ्क्षाम् उत्थाप्य विनियोगः क्रियते। इयं स्थितिरस्ति। अतः विकृतौ प्रकरणप्रमाणं विनियोजकं न भवति इति सामान्यरीतिः। परन्तु यत्र विकृतौ प्रकृतितः अतिदेशेन प्राप्तव्यम् एकम् अनूद्य अङ्गम् अनूद्य कश्चन विशेषो विधीयते, तदपि प्राकृतस्य कस्यचित् स्थाने तद् बाधित्वा विधीयते, तादृशस्थलेपि विकृतौ प्रकरणविनियोगः सम्भवति इति अत्र ग्रन्थे निरूपणीयम्। तस्य उदाहरणं भवति औदुम्बरो यूपो भवति। इदं ज्ञायते वा? तत्र किं भवति? प्रकृतितः यूपः अतिदेशेन प्राप्नोति, परन्तु प्रकृतौ खादिरो यूपः अस्ति,
अत्र तु अस्मिन् प्रकरणे औदुम्बरः इति औदुम्बरत्वं विधीयते। खादिरत्वं बाधित्वा प्रकृतितः समग्रा इति कर्तव्यता यदा अन्विता भवति विकृतौ तदा विकृति भावनायाः कसंभावाकाङ्क्षा पूर्तिः एकमपि किञ्चित् नागतं चेत् तदानीं तत्र वा न आगच्छति चेत् तदानीं किं भवति, सा आकाङ्क्षा तिष्ठति। स्थितायामेव इति कर्तव्यताकाङ्क्षायां नूतनः यः विशेषः अत्र विकृतौ विधीयते तस्य अन्वयः क्रियते चेत् अत्रापि प्रकरणस्वरूपं निर्वहति। इदं स्पष्टं। प्रकृतस्थले रूपपृष्ठभावेन खादिरत्वस्याप्यन्वयः भवति चेत् तदानीं विकृतिभावनायाः इति कर्तव्यताकाङ्क्षा पूर्णा भवेत्। परन्तु तथा नास्ति। खादिरत्वं न अतिदिश्यते। रूपः अतिदेशेन प्राप्तः, परन्तु खादिरत्वं तु अभाविनं बाधम् आलोच्य तथैव तिष्ठति। तदंशे अतिदेशः न कल्प्यते। तर्हि आकाङ्क्षा तिष्ठति तथैव इति कर्तव्यताकाङ्क्षा अस्ति खलु। न औदुम्बरत्वस्यापि आकाङ्क्षा अस्ति, विकृतिभावनायाः अपि कसंभावाकाङ्क्षा अस्ति। तर्हि उभयाकाङ्क्षा प्रकरणेन विनियोगः भवति। इदमेव उदाहृतम्। इदं यदा उदाहृतं तदा झटिति केचन किं वदन्ति, पृषदाज्ये नानुयाजान्यजति इत्यत्र यत् पृषदाज्यमस्ति तदपि प्रकरणेन विकृत्यङ्गम् इति केचित् आचार्याः वदन्ति। पृषदाज्ये नानुयाजान्यजति इति तु पशौ वर्तते, पशुयागे। अनुयाजास्तु दर्शपूर्णमासयोर्विहिताः सन्ति। आज्येन कर्तव्याः दर्शपूर्णमासयोः ते अनुयाजाः भवन्ति। पशुयागः दर्शपूर्णमासयागस्य विकृतिः भवति। तर्हि प्रकृतितः तत्र अनुयाजाः प्राप्यन्ते, अनुयाजाः आगच्छन्ति। तत्र केवलम् आज्यं प्रकृतौ अनुयाजद्रव्यमासीत्। इदानीं तु पृषदाज्यं विधीयते। यथा खादिरत्वस्थाने औदुम्बरत्वं विधीयते नूतनं, तद्वत् आज्यस्थाने पृषदाज्यं विधीयते इति कृत्वा बाधं पर्यालोच्य अतिदेशावसरे अनुयाजद्रव्यम् आज्यं नातिदिश्यते इति वक्तव्यम्। तर्हि यावत्पर्यन्तम् अनुयाजद्रव्यम् आज्यम् अतिदेशेन न प्राप्तं तावत्पर्यन्तं कथं भाव्येत् इति अत्र उत्थिता आकाङ्क्षा तिष्ठति। तस्यां स्थितायां पृषदाज्येन अनुयाजानेजति इत्यनेन पृषदाज्यं द्रव्यं विधीयते चेत् तर्हि उभयोः आकाङ्क्षा उभयाकाङ्क्षा जाता, प्रकरणेन अन्वयो भवति इति केचिदाचार्याः। अयम् एकः कल्पः जातः। औदुम्बरो यूपो भवति इत्यनेन समानः अयं पक्षः वर्तते। इदानीं ग्रन्थकारस्य तातचरणाः तत्र वदन्ति। ग्रन्थकृत् तातपादाः किं वदन्ति? ते वदन्ति भवता पृषदाज्यं विकृत्यङ्गम् इति उच्यते खलु, तत् तेभ्यः न रोचते। ते कथयन्ति पृषदाज्यं तु अनुयाजार्थम्, अनुयाजाः अङ्गयागाः भवन्ति। प्रधानभूतयागस्तु पशुयागः। एवञ्च अनुयाजाङ्गत्वमेव पृषदाज्यस्य, न तु पशुयागाङ्गत्वम्। पशुयागस्तु प्रधानयागः, तदीय अङ्गयागाः भवन्ति अनुयाजागाः। अनुयाजार्थत्वं पृषदाज्यस्य भोः, पशुयागाङ्गत्वं वयं न स्वीकुर्मः। किमर्थम्? अंगार्थत्वम् अस्ति, पशुयागार्थत्वं भवितुमर्हति खलु। अंगानां प्रधानस्यैव उपकारकत्वं स्वीकृतं किल। तर्हि अंगद्रव्यस्यापि अंगयागीयद्रव्यस्यापि प्रधानार्थत्वं भवितुमर्हति न। तत्र दीक्षणीयावाङ्नियमन्यायविरोधः आयाति। दीक्षणीयावाङ्नियमः इत्युक्ते कोऽर्थः इत्युक्ते
तत्र स्वरविशेषाः क्रमेण ज्योतिष्ठोमयागे विहिताः सन्ति। प्रायणीया इति एका इष्टिः, तत्र मन्द्रस्वरः विहितः। आतिथ्येष्टिः इति अपरा इष्टिः। मन्द्रतरम् आतिथ्यायां, तत्र मन्द्रतरम् इति स्वरः विशेषः। उपसत्सु उपांशुस्वरः। एवं तत्र तत्र या यत्किञ्चित् प्राचीनमग्निष्वम्यात् तेन उपांशु चलन्ति इति उपांशुस्वरः। अस्मिन् क्रमे दीक्षणीया विषये एकं वाक्यमस्ति। यावत्या वाचा कामयीत तावत्या दीक्षणीयायाम् अनुब्रूयात्। एवञ्च दीक्षणीयेष्टौ एकः कामस्वरः विहितः अस्ति। उपांशुः मन्त्रः उच्चैः एवं रीत्या नास्ति, यथा कामना वर्तते कामस्वरः यजमानेन यथा यदि इष्यते सः स्वरः स्वीकर्तव्यः। अयं कामस्वरः दीक्षणीयाङ्गं वा दीक्षणीयापूर्वप्रयुक्तो वा उत दीक्षणीयायाः अंगी प्रधानभूतः यः ज्योतिष्ठोमः तदपूर्वप्रयुक्तो वा इति विचार्य दीक्षणीयेष्टिजन्यम् एकम् अपूर्वं सन्निहितं वर्तते, इदानीमेव उत्पत्स्यते, तर्हि तदेव अत्र प्रयोजकं भवितुमर्हति, न तु दूरवर्ति तेन व्यवहितं ज्योतिष्ठोमः पूर्वम् इति नियमः उक्तः। सन्निहितं प्रयोजकं लभ्यते चेत् तेन व्यवहितं दूरस्थं प्रयोजकं नाङ्गीकर्तव्यम् इति दीक्षणीया वाङ्नियमन्यायः। अयं न्यायः अत्र आनेतुं शक्यते। यतः अनुयाजाः भवन्ति यागाः, यागानाम् अपूर्वजनकत्वं क्लिप्तमस्ति। तर्हि अनुयाजयागोद्देशेन विधीयमानं पृषदाज्यम् अनुयाजापूर्वप्रयुक्तमेव भवति। किमर्थं विकृत्यपूर्वपर्यन्तम् अनुधावनं? तथा च सन्निहितम् अनुयाजापूर्वं परित्यज्य व्यवहितं विकृत्यपूर्वं किमर्थं स्वीकर्तव्यम् पृषदाज्यप्रयोजकत्वेन? अतः ग्रन्थकारस्य तात्पर्यचरणाः वदन्ति अत्र विकृत्यङ्गत्वमेव नास्ति, दूरे प्रकरणाद् विकृत्यङ्गत्वम्, अतः इदं न उदाहरणं भवति इति ते तत् निरस्तवन्तः। परन्तु वयं तु अङ्गीकृत्यापि विकृत्यर्थत्वं ब्रूमः। न्यायप्रकाशकारः सः वदति भवतु वा विकृत्यर्थं, मया तेषां विरोधेन उच्यते इति नास्ति, अस्तु भवतां मतम् अनुसृत्य पृषदाज्यस्य विकृत्यर्थत्वं भवति, तथापि प्रकरणमत्र विनियोजनं न भवितुमर्हति इति एतैः निरूप्यते। कथं? प्रकृतितः यत्किञ्चित् द्रव्यम् अतिदेशेन प्राप्तव्यं नातिदिश्यते, भाविनं बाधम् आलोच्य तदंशे अतिदेशः न कल्प्यते इति यदा स्थितिः, तदा यावत्पर्यन्तं तत्स्थाने द्रव्यान्तरं न आयाति तावत्पर्यन्तं विकृतेः कथं भावाकाङ्क्षा तिष्ठति इति पूर्वम् अस्माभिः उदाहरणे दृष्टमस्ति। तद्वत् प्राकृतस्य कस्यचित् गुणस्य स्थाने यदि विकृतो नूतनं किञ्चित् गुणान्तरं विहितं स्यात् तदा इयं स्थितिः सम्पद्यते। प्रकृते तथा नास्ति। ऋषराज्येन अनुयाजान् यजति इत्यत्र आज्यमेव किञ्चित् विशिष्टं ऋषदाज्यं भवति। दधिमिश्रितम् आज्यं ऋषदाज्यशब्देन उच्यते। एवञ्च आज्यमेव तत् प्रकृतौ यद् आज्यमस्ति तद् आज्यमपि अत्र आगतं, तस्य बाधा न जातः। तस्मिन् आज्ये दधिमिश्रणमपि अधिकं कर्तव्यम् इति अत्र विधीयते। तर्हि प्राकृतस्य कस्यचित् अतिदेष्टव्यस्य पदार्थस्य स्थाने इदं पृषत्वम् आगतं वा? नागतं। तर्हि एतद् विधानकाले आज्येन सह सर्वमपि प्रकृतितः अत्र अतिदिष्टमेव इति कृत्वा अतिदेशेन विकृतेः कथं भावनाकाङ्क्षा शान्ता। इतः परं प्राकृते आज्ये पृषदाज्येन इति वाक्येन पृषत्वम् इति यो विशेषः गुणः विधेयः, तस्य अन्वयकाले विकृतेः कथं भावनाकाङ्क्षा नास्ति इति कृत्वा अत्र प्रकरणं विनियोजकं भवितुं न।
अतः केचिदाचार्याः औदुम्बरो यूपो भवति इति उदाहरणेन तुल्यम् इदम् उदाहरणम् इति स्वीकृत्य अत्र विकृतौ अपि प्रकरणप्रमाणेन विनियोगः जातः इति वदन्ति। ग्रन्थकृत् तातचरणाः इदं विकृतो विनियोगः इत्येव वक्तुं न शक्यते, अनुयाजार्थमेव विनियोगः पृषदाज्यस्य, एवञ्च अस्य सम्बन्धः सर्वथा नास्ति इति ते वदन्ति। ग्रन्थकृतः किं वदन्ति, अस्तु विकृत्यङ्गत्वं पृषदाज्यस्य विकृत्यर्थत्वं भवतु, तथापि प्रकरणेन न भवितुमर्हति, यतः प्रकृतितः समस्त इति कर्तव्यता प्राप्त्यनन्तरम् आकाङ्क्षायां निवृत्तायां सत्यां प्राकृते आज्ये विशेषः कश्चन विधीयते अस्मिन् वाक्ये, तर्हि अत्र इति कर्तव्यतायाः आकाङ्क्षायाः पुनरुत्थापनं नाम स्थितिः नास्ति इति कृत्वा उभयाकाङ्क्षाप्रकरणं न भवितुम् अर्हति। वाक्यप्रमाणेन इति न, स्थानप्रमाणेन ग्रन्थं पश्यतु। तत्र तादृशस्थले अस्य विकृत्यर्थत्वं वक्तव्यं चेत् स्थानप्रमाणेन वक्तव्यम्। यदि आज्यार्थत्वं वक्तव्यं तदा तु समभिव्याहारात्मकं वाक्यं। कथं वाक्यं, का पङ्क्तिरस्ति पश्यतु। तत् एवं बृहदाज्येन लब्धम्। अन्तिमे अतश्च विद्यमानस्य पृषदाज्यस्य वाक्यप्रतिपन्नेन अनुयाजारूपेण वाक्यप्रतिपन्नेन, वाक्यप्रमाणेन इति नास्ति। पृषदाज्येन अनुयाजान् यजति इति अनुयाजपदं वर्तते खलु, तत्र अनुयाजोपस्थितिः वर्तते। एवञ्च तादृश अनुयाजार्थत्वेनैव पृषदाज्यानां विनियोगः। समीचीनम्। परन्तु अनुयाजार्थत्वं वाक्यप्रमाणेन इति किमर्थं, पृषदाज्येन इति श्रुत्या एव वक्तुं शक्यते, तदपेक्षया प्रथमं प्रमाणं, वाक्यापेक्षया अपि प्रबलं प्रमाणम्। एवञ्च पृषदाज्येन इति तृतीया श्रुतिः अस्ति, तृतीया श्रुत्यैव अनुयाजार्थत्वेन विनियोगः भवति। परन्तु विकृत्यर्थत्वं वक्तव्यं, विकृत्यङ्गत्वं वक्तव्यं चेत् विकृतेः उपस्थापकम् अत्र वाक्यं, वाक्ये किञ्चित् पदं नास्ति। एवं विविच्य अवगन्तव्यम्। अनुयाजार्थत्वं वक्तव्यं चेत् तदानीं श्रुतिरेव प्रमाणम्। विकृत्यङ्गत्वं वक्तव्यं चेत् प्रकरणं प्रमाणम् इति तैः प्राग् उक्तमासीत्। इदानीं प्रकरणमपि न, वाक्यमपि न, स्थानं प्रमाणं ग्रन्थकृत् मते। परन्तु ग्रन्थकृत् तातचरणानां मते विकृत्यर्थत्वं नास्ति, अनुयाजाङ्गत्वमेव अस्ति। पठता जाता? निरूपया। आराद् दूरसमीपयोः इति कोशः। रघुवंशे समर्च्यम् आरादभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः। अत्र आरात् इति समीपे इति अर्थः। परन्तु आरादुपकारकं सन्निपत्योपकारकम् इति यदा भवति तदा आराद् इत्युक्ते दूरे। किमस्ति, सन्निपत्योपकारकं यस्य उपकारकं तत् स्वरूपे उपयुज्यते, तत् स्वरूपसिद्धये भवति। आरादुपकारकं तत् स्वरूपसिद्ध्यर्थं नास्ति। सिद्धे स्वरूपे तेन इतः परं कार्यं करणीयं किल, किमपि कार्यम् उत्पादनीयं, तदर्थम् उपकारं करोति आरादुपकारकम्। अतः स्वरूपोपकारकापेक्षया अस्य उपकारकस्य किञ्चित् दूरे स्थित्वा कार्यकारित्वं कल्प्यते। अतः आरादुपकारकम् इति शब्दः प्रयुज्यते। समाप्तः। सर्वेषां सन्देहः कोऽपि नास्ति खलु? सन्तोषार्थं विमृशति मुहुः सद्भिरध्यात्मविद्याम् इति वेदान्तविचारः सन्तोषार्थमेव भवति इत्युच्यते।
अयं तु वेदविचारः सर्वात्मना आत्मसिद्धान्ते मीमांसा एकमेव शास्त्रम् अतः वेदार्थविचारः इत्येव अङ्गीक्रियते अतः सन्तोषार्थमेव सर्वं परन्तु अस्माकं सन्तोषाय भवति आचार्याणां तु दशवादने आरब्धः एतावत्पर्यन्तम् एकमपि क्षणम् एतैः तूष्णीं नैव स्थितम् अस्माभिः पृच्छ्यते तैः अद्भुतरूपेण समाधीयते सन्तोषः जातः सुदिनं भवति ह्यः श्रीवैकुण्ठ एकादशी ह्यः अपि वेदान्तविचारे एव न द्वादश्याः परं व्रतम् इत्युच्यते अतः द्वादशी दिनेपि सामान्यतः पारणाम् अकृत्वा वयम् आगत्य पृच्छामः अधुना तु अद्य अल्प द्वादशी भवति अतः प्रातः एव पारणकार्या अतः सर्वं समाप्यैव अधुना विचारः कृतः यावन्तः सन्देहाः भवन्ति तावन्तः पृष्टाः अस्मत् छात्रैः मत्वरक्षणाविचारः एवं प्रषदाध्ययन अनन्तरं कर्ताक्षेपणभ्यः आराधोपकारकं सन्निपत्योपकारकं सर्वमपि विषये जातम् एतैः क्रोडीकृतम् अस्माभिः किमुक्तं पूर्वं न्यायप्रकाशे यद्यत् विचारितम् एतावत्पर्यन्तं तत्सर्वं सङ्गृह्य कृपया वक्तव्यम् इति छात्राणां प्रश्न उत्तर वक्तव्यानुगुणम् आचार्यैः सर्वं सङ्कलितं भवति अतः एतेभ्यः वयं किं नमस्कुर्मः पुनः पुनः नमस्ते पुनस्ते नमः धन्यवादाः अधुना यत्किञ्चित् अधुना सर्वे आगच्छन्तु यतः सायङ्काले भविष्यन्ति परन्तु यदि पृथक् छायाचित्रं नैव स्वीक्रियते आगे आ जाओ